नमस्कारः भवतां सर्वेषां ज्ञानपिपासु छात्राणां ई पाठशालायाः स्नातकोत्तर पाठ्यक्रमस्य अस्यां कक्षायां स्वागतं व्याहरामि। अस्य पाठस्य विवरणं एवं रूपेण विद्यते। ज्योतिषगणितं पंचमं इदं पत्रं सूर्यसिद्धान्तस्य पूर्वार्धं सप्तमः पाठः यस्य विषयः सृष्ट्यादितो गतकालानयनम्। कस्यापि कार्यस्य किमपि उद्देश्यं भवत्येव, अन्यथा अस्माकं प्रवृत्तिः तस्मिन् कार्ये न भवति। अतो अस्मात् कारणात् अस्य पाठस्यापि बहूनि उद्देश्यानि सन्ति। शास्त्रकारैः उक्तं प्रयोजनमनुदिश्य मन्दोपीनः प्रवर्तते। एतदर्थम् अस्य पाठस्य यानि उद्देश्यानि सन्ति तान्यत्र मया उपस्थाप्यन्ते। अस्य पाठस्य माध्यमेन प्राचीनभारतीयमताभिप्रायिककल्पादिसृष्ट्यादिकालभेदयोः ज्ञाने छात्राः प्रवीणाः भविष्यन्ति। सहैव सृष्ट्यादितः गतकालानयनज्ञाने छात्राः पटाः भविष्यन्ति। भारतीयसभ्यता सम्पूर्णविश्वस्य प्राचीनतमा सभ्यता विद्यते। मानवसभ्यतायाः उद्भवकालादेव अस्याः गौरवं सर्वातिशायि वर्तते। यदा विश्वस्य अन्यस्थलेषु मानवाः विकासपथस्य प्रथमसोपाने आरूढाः आसन्, तदा अस्याः आर्यावर्तभूमेः महर्षयः मनीषिणश्च स्वज्ञानतपोबलानुरोधेन नित्यनूतनाविष्कार अनुसन्धानादिभिः संसारं चमत्कृतवन्तः। अस्य ज्ञानं वैदिकवाङ्मयावलोकनेन जायते। कालमापनस्य महत्त्वं वैदिकवाङ्मये पदे पदे दरीदृश्यते। वेदानां नेतृत्वेन अङ्गीकृते ज्योतिषशास्त्रे अतीव प्राचीनकालादेव कालमापनस्य परम्परा प्राप्यते। शास्त्रस्यास्य मुख्यप्रयोजनं ग्रहगणना एव वर्तते। ग्रहकालगणनयोः अन्योन्याश्रितसम्बन्धः विद्यते। प्रायः सर्वेषु सिद्धान्तग्रन्थेषु अस्मादेव कारणात् आदौ एव कालगणना कृता विद्यते आचार्यैः। आधुनिककालेऽपि विदुषां कृते अतीव जटिलोऽयं प्रश्नः यत् कदा सृष्टेः आरम्भः अभूत्। विभिन्नवैज्ञानिकाः स्वस्वकृतानुसन्धानानुरोधेन प्रसङ्गेऽस्मिन् स्वस्वमतानि उपस्थाप्यन्ते। प्राचीनसंस्कृतवाङ्मये उपस्थापितेषु अनेकेषु मतेषु सूर्यसिद्धान्तीयमतमिदं पाठेऽस्मिन् अस्माभिर्विचार्यते। तत्र मध्यमाधिकारोक्तश्लोकानुसारं ब्रह्मणः दिनादौ कल्पारम्भे सृष्टेः रचना जाता। सृष्टेः रचनाकाले अनेकद्रव्यवर्षाणि व्यतीतानि, तदनन्तरं सृष्टेः आरम्भः जातः। एवं प्रकारेण कल्पादिसृष्ट्यादिकालयोः मध्ये यदन्तरं प्राप्यते तदन्तरं निश्चितरूपेण अस्माकं ज्योतिषशास्त्रीयग्रन्थेषु प्राप्यते। ज्योतिषशास्त्रीय अपरमतानुसारं कल्पादौ एव सृष्ट्यादिः, न तत्र कल्पादि सृष्ट्यादि कालयोर्मध्ये कश्चन भेदः। वस्तुतस्तु प्रत्यक्षावलोकनेन गणितसहाय्येन प्रभावानुरोधेन येन केनापि माध्यमेन वा अनयोर्कालभेदः न ज्ञातुं शक्नुमः। अनेन कालभेदेन ग्रहस्पष्टीकरणादिप्रक्रियासु किमपि अन्तरं न जायते। अतः अतीव दुष्करोऽयं निर्णयः यत् कः पक्षः समीचीनः। अपि च प्रभावशून्यत्वात् अस्य आवश्यकता अपि नास्ति। यद्यपि व्यावहारिकरूपेण वयं पश्यामः यत् ब्रह्मणः
दिवसकल्पावसाने रात्रिकल्पारंभे सकलसृष्टेः लयो जायते। अतः रात्रिकल्पावसाने दिनकल्पारंभानन्तरं ग्रह नक्षत्र देव दानव मानव सहित सकल सृष्ट्युत्पत्त्यर्थं कालस्तु नूनम् अपेक्षते। अतः प्रसंगेस्मिन् सूर्यसिद्धान्तीयोऽयं पक्षः तर्कसंगतः प्रतिभाति। पाठेस्मिन् बहूनि पारिभाषिक पदानि आगतानि, येषां स्पष्टीकरणं यदि आदौ एव स्यात् तदा पाठ ज्ञाने कोऽपि काठिन्यं न आगमिष्यति। अतः पाठेस्मिन् यानि पारिभाषिक पदानि आगतानि तान्यत्र मया पूर्वमेव उपस्थाप्यन्ते। यथा पाठेस्मिन् कल्पः शब्दः पठितः, तस्य कल्पशब्दस्य को अर्थः, तस्य मानं किं भवति, अस्माकं मनसि शंका जायते। अतः कल्पः नाम एक सहस्र महायुगानां समाहारः, सः एव कल्पः भवति। यथा ब्रह्मणः अहोरात्रप्रमाणं कल्पद्वयात्मकं भवति। अयं पक्षः कल्पः यः विचार्यते अस्माभिः, अयम् एषा परिभाषा कल्पस्य विद्यते। द्वितीयः शब्दः सृष्टिः। सृष्टिः नाम ग्रह नक्षत्र देव दानव मानव प्रस्तर वनस्पत्यादि सकलचराचराणां सृजनं सृष्टिः। सृष्ट्युत्पत्तौ एतेषां समेषाम् उत्पत्तिः, सृष्ट्यन्ते च लयो जायते। घनः तृतीयः, गणितीयप्रक्रियासु घनः शब्दः बहुत्र प्रयुज्यते। तत्र घनः नाम समत्रिघातः घनः प्रदृष्टः। इत्यनुसारेण कस्यापि संख्यायाः तयैव संख्यया वारद्वयं संगुणनं घनः भवति। अस्य पाठस्य सृष्ट्यादितो गतकालानयनस्य यः खलु पक्षः विद्यते, अनेन वृत्तचित्रमाध्यमेन ज्ञातुं शक्यते। यथा ब्रह्मदिवसारम्भः अर्थात् कल्पारम्भः, ततः सृष्ट्यारम्भकालयोर्मध्ये किमप्यन्तरमत्र सूर्यसिद्धान्तीयपक्षे विद्यते एव। तत्र मूलश्लोकेऽपि मिलति यत् तयोर्मध्ये चत्वारि सप्त चत्वारि शून्यद्वयं मितानि दिव्यवर्षाणि सृष्ट्यादिकालतः पूर्वं यदा ब्रह्मणः कल्पारम्भः जातः ततः सृष्ट्यारम्भकालपर्यन्तम् एतन्मितानि दिव्यवर्षाणि व्यतीतानि। मूलश्लोकेऽपि सूर्यसिद्धान्ते एवं प्रकारेण मिलति यत् परमायुः शतं तस्य तया होरात्रसङ्ख्यया आयुषोर्ध्वमितं तस्य शेषकल्पोऽयमादिमः कल्पादस्माच्च मनवः षड्व्यतीताः ससन्धयः वैवस्वतस्य च मनोर्युगानां त्रिघनो गतः अष्टाविंशाद्युगादस्माद्यातमेतत्कृतं युगम्। अतः कालं प्रसङ्ख्याय संख्यामेकत्र पिण्डयेत्। एवं प्रकारेण तत्र सूर्यसिद्धान्तोक्तश्लोकेन वयं ज्ञायते यत् तस्य परमायुः तया अहोरात्रसङ्ख्यया शतं भवति। आयुषः अर्धमितं तस्य अर्थात् दलं मितं तस्य, अयम् आदिमः शेषकल्पः, अस्मात् कल्पात् ससन्धयः षड्मनवः व्यतीताः। तथा च वैवस्वतस्य मनोः युगानां त्रिघनः अर्थात् अष्टाविंशाद् युगात् एतत् कृतं युगं व्यतीतम्। अतः उपरोक्तसङ्ख्यां पिण्डयेत्। एषा व्याख्या तत्र सूर्यसिद्धान्तश्लोकस्य विद्यते। सारल्येन वयं वक्तुं शक्नुमः यत् ब्रह्मायुषः तेषामेव दिनमानानुरोधेन शतवर्षात्मकं भवति। सूर्यसिद्धान्तरचनाकाले ब्रह्मणः अर्धायुः व्यतीतम्, शेषस्य आयुषः अयम् आद्यः कल्पः प्रचलति।
कल्पस्यापि ससंधयः षड्मनवः याताः तथा च वर्तमाने प्रचलितस्य सप्तमस्य वैवस्वतस्य मनोः सप्तविंशति महायुगाः गताः तथा च अष्टाविंशतितमस्य महायुगस्य सत्ययुगोऽपि गतः अतः कालगणनार्थम् एताः उपर्युक्तसंख्याः संकलयेत् एवं प्रकारेण तत्र विशेषोऽपि विद्यते यद्यपि ब्रह्मणः अनेककल्पात्मकायुः प्रसंगः अत्र प्रचलति परन्तु वस्तुतः ग्रहगणिते गतकल्पानां किमपि प्रयोजनं न भवति वर्तमानकल्पादेव ग्रहगणितप्रक्रिया क्रियते विद्वद्भिः गणितीयप्रयोजनस्य अभावेऽपि सनातनधर्माविलम्बिनः जनाः श्रुति स्मृति पुराणोक्तयज्ञयागादि धार्मिकविधानेषु आदौ एव क्रियमाणस्य सङ्कल्पस्य यत्स्वरूपं विद्यते तस्मिन् स्वरूपे कालनिर्धारकतत्त्वानां निर्धारणे आर्षत्वेन विभूषिते सूर्यसिद्धान्ते आधाररूपेण स्वीक्रियन्ते एतदर्थमेव तत्र ओम विष्णुर्विष्णुर्विष्णुः अद्य श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे इत्येवं प्रकारेण तत्र जनाः कुर्वन्ति सङ्कल्पम् एवमेव तत्र कल्पारम्भकालात् सृष्ट्यारम्भकालयोर्मध्ये यदन्तरं सृष्टिरचनायां जातः सृष्टिरचनायां व्यतीतः तस्य मूलश्लोकत्वेन सूर्यसिद्धान्ते प्राप्यते यथा ग्रहरक्षदेवदैत्यादि सृजतोऽस्य चराचरं कृताद्रिवेदा दिव्याब्दाः शतघ्ना वेधसो गताः वेधसः ब्रह्मणः शतघ्ना दिव्याब्धाः कृताद्रिवेदा दिव्याब्धाः गताः तत्र व्यतीताः अर्थात् ग्रह रक्ष दैत्यादि एतेषां रचनायां ब्रह्मणः यावत् कालः व्यतीतः तस्य प्रमाणं श्लोकेस्मिन् पठितं वर्तमान कल्पारम्भे ब्रह्मदिवसारम्भः जातः रात्रिकल्पावसानानन्तरं ब्रह्मा उत्थाय सृष्टिकाले प्रवृत्तो अभूत् तत्र ग्रह नक्षत्र देव दैत्य मनुष्य पशु पक्षी पर्वत वृक्षा वृक्षेत्यादि चराचर जगत् सृष्टौ ब्रह्मणः चत्वारि सप्तचत्वारि शून्यद्वयं मितानि दिव्यवर्षाणि व्यतीतानि तत्र यतः षष्ट्युत्तरत्रिशतसौरवर्षैः एकं दिव्यवर्षम् अतः कल्पादितः सृष्टिकालं यावत् एकं सप्त शून्य षड् चत्वारि शून्यत्रयं मितानि सौरवर्षाणि यातानि ततः परं ब्रह्मणा सृष्टिः प्रचालिता अतः कल्पादिताः एतावत् कालानन्तरं सृष्टेः रचना जाता सृष्ट्युत्पत्तिकालः एवं समीकरणमाध्यमेन अत्र प्रदर्श्यते सृष्ट्युत्पत्तौ यः कालः व्यतीतः तस्य दिव्यवर्षप्रमाणेन अत्र चत्वारि सप्त चत्वारि शून्यद्वयं मितानि दिव्यवर्षाणि व्यतीतानि यतोहि एकस्मिन् दिव्यवर्षे सौरवर्षप्रमाणं षष्ट्युत्तरत्रिशतं भवति अतः चत्वारि सप्त चत्वारि शून्यद्वयं मितानि दिव्यवर्षाणि तेषां मानानां सौरवर्षमाने यदि परिणयनं क्रियते तदा एकं सप्त शून्य षट् चत्वारि शून्यत्रयं मितानि सौरवर्षाणि भवन्ति एवं तत्र वर्तमान ग्रन्थारम्भ वा ग्रन्थप्रणयनकालपर्यन्तं यः कालः व्यतीतः तस्य गणना मूलश्लोके तत्र सूर्यसिद्धान्ते एवं प्रकारेण विद्यते षण्मनूनां तु सम्पीड्य कालं तत्सन्धिभिः सह कल्पादिसन्धिना सार्धं वैवस्वतमनोस्तथा युगानां त्रिघनं यातं
तथा कृतयुगम त्विदम प्रोज्य सृष्टेस्ततः कालम पूर्वोक्तम दिव्य संख्यया सूर्याब्द संख्यया गेयाः कृतस्यान्ते गता अमी ख चतुष्क यमाद्र्यग्नि शररंध्र निशाकराः। एवं प्रकारेण कल्पादि संधिना सार्धम षण्मनूनां तु तत्संधिभिः सह कालम संपीड्य अर्थात षण्मनूनां अर्थात विगतानां स्वयंभुवादीनां मनूनां सौरवर्षात्मकं प्रमाणं तत्तद् मनुसंबंधिभिः सह कल्पादि संधिना कल्पादौ च कृताब्द तुल्य संधिः भवति। ततश्च तिघनं तथा तु इदं कृतयुगं यातं दिव्य संख्यया पूर्वोक्तं सृष्टेः कालं प्रोज्य कृतस्यान्ते सूर्याब्द संख्यया ख चतुष्क यमाद्र्यग्नि शररंध्रनिशाकराः अमी संख्यागताः। सारल्येन वयं वक्तुं शक्नुमः यत् षण्णां गतमनूनां कालं तेषां संधिभिः कल्पादिसंधिना च साकं योजनीयं तदनन्तरं वर्तमाने प्रचलितस्य वैवस्वतं नामधेयस्य सप्तमस्य मनोः गतानां सप्तविंशतिमहायुगानां तथा च अष्टाविंशतितमस्य महायुगस्य कृतयुगीयमानमपि पिण्डीकृत्य पूर्वागतायां संख्यायां योजनीयम्। एवं प्रकारेण कल्पारम्भतः सप्तममनोः अष्टाविंशतिमहायुगस्य कृतयुगान्तं यावद् ग्रन्थप्रणयनकालपर्यन्तं गतसौरवर्षाणि आगच्छन्ति। कल्पादितः ग्रन्थारम्भकालावधिकेभ्यः गतादेभ्यः एभ्यः यदि कल्पादितः सृष्ट्यादिं यावद् विद्यमानं कालखण्डं विशोध्यते तर्हि मूलश्लोकोक्त सौरवर्षाभिप्रायिक गतवर्षसंख्या भवति। अर्थात् सृष्ट्यारम्भकालतः एकं नव पञ्च त्रीणि सप्त द्वयं शून्यचतुष्टयं मितवर्षाणि सौरवर्षाणि युगेस्मिन् भगवता श्रीसूर्येण ग्रन्थस्य उपदेशः मयाय प्रदत्तः। अतः प्रकारान्तरेण स्पष्टः वर्तते यद् ब्रह्मदिनारम्भे कल्पादितः आद्यकृताब्दतुल्यसन्धिः प्रथममनोः त्रीणि महायुगानि चतुर्थमहायुगस्य सत्ययुगं त्रेतायुगस्य च अष्टशतोत्तरैकसहस्रदिव्यवर्षाणि सृष्टिनिर्माणकाले व्यतीतानि। एवं प्रकारेण कल्पादितः चत्वारि सप्त चत्वारि शून्यद्वयं मितं दिव्यवर्षानन्तरम् आद्यस्वायम्भुवमनोः चतुर्थमहायुगीयत्रेतायुगस्य एक अधिक अष्टशतोत्तरैकसहस्रतमे दिव्यवर्षारम्भे सृष्ट्यारम्भः जातः। सरलतयावबोधनार्थं समीकरणमाध्यमेन अत्र प्रदर्श्यते यत् कल्पादितः ग्रन्थारम्भकालावधिः यत् सौरवर्षप्रमाणेन अत्र उपस्थाप्यते एकं नव सप्त शून्य सप्त अष्ट चत्वारि शून्यत्रयमितानि सौरवर्षाणि। कल्पादितः सृष्ट्यादिं यावत् गतकालावधिः एकं सप्त शून्य षट् चत्वारि शून्यत्रयं मितानि सौरवर्षाणि भवन्ति। अतः सृष्ट्यादितः ग्रन्थरचनाकाल गतकालावधिः एकं नव पञ्च त्रीणि सप्त द्वयं शून्यचतुष्टयं मितानि सौरवर्षाणि व्यतीतानि। क्षेत्रप्रदर्शनेनापि अत्र द्रष्टुं शक्नुमः यत् कथमत्र सन्धिनां सङ्केतः चतुर्दशमनूनां सङ्केतः सृष्ट्यादितः ग्रन्थारम्भकालयोर्मध्ये यदन्तरं तस्य प्रदर्शनं यथा विवरणम् अस्य चित्रस्य यत् एककतः पञ्चदशकपर्यन्तम् एकक द्वितीयक तृतीयक चतुर्थक पञ्चक एवं प्रकारेण तत्र पञ्चदशसन्धयः प्रदर्शिताः तथा च चतुर्दशमनूनां
संकेत माध्यमेन तत्र स्वायंभुवः प्रथमः द्वितीयः स्वारोचिषः तृतीयः उत्तमजः चतुर्थः तामसः पंचमः रैवतः षष्ठः चाक्षुषः सप्तमः वैवस्वतः एवं प्रकारेण अग्रे सावर्णिः दक्षसावर्णिः ब्रह्मसावर्णिकः धर्मसावर्णिकः रुद्रपुत्रः रौच्यः भौतिकः एवं प्रकारेण अ इत्यक्षरेण कल्पारंभबिंदुः स इत्यनेन कल्पावसान बिंदुः ब सृष्ट्यारंभबिंदुः द वर्तमान काल प्रदर्शकः अतः असतः यः कल्पः सः ब्रह्मदिवसः यस्य प्रमाणं चत्वारि त्रीणि द्वयं शून्य सप्त सप्त शून्यानि सौरवर्ष वितानि सौरवर्षाणि तथा च अद कल्पारंभात वर्तमान काल पर्यंत कालखंडः यः व्यतीतः तस्य मानं एकं नव सप्त द्वय नव चत्वारि नव एकं एकं षट् मिताः गतसौराब्दाः तथा च ब द अर्थात् सृष्ट्यारंभतः वर्तमान काल पर्यंत कालखंडः यः तस्य मानं एकं नव षट् पंच अष्ट अष्ट पंच एकं एकं षट् मिताः गतसौराब्दाः ब द सृष्ट्यारंभतः वर्तमान काल पर्यंत कालखंडः एकं नव षट् पंच अष्ट अष्ट पंच एकं एकं षट् मिताः गतसौराब्दाः अ ब कल्पारंभ सृष्ट्यारंभ कालयोः अंतरम् तत्र एकं सप्त शून्य षट् चत्वारि शून्य त्रयम् मिताः सौराब्दाः अस्य गणितीय व्याख्या चेत् क्रियते तर्हि कल्पादितः ग्रंथारंभकालं यावत् गत दिव्याब्दानां मानप्रदर्शनम् इदानीं विक्रियते यथा कल्पादिसन्धिः तत्र चत्वारि अष्ट शून्य द्वयम् मितानि दिव्यवर्षाणि षण्मनवः तत्र पंच एकम एकम द्वे शून्यत्रयम् मितानि दिव्यवर्षाणि षण्मनूनां षट् सन्धयः तासां मानानि द्वे अष्ट अष्ट शून्य द्वयम् मितानि दिव्यवर्षाणि सप्तममनोः सप्तविंशति महायुगानि तत्र त्रीणि द्वे चत्वारि शून्यत्रयमितानि दिव्यवर्षाणि अष्टाविंशतितममहायुगस्य कृतयुगम् यस्य मानं चत्वारि अष्ट शून्यद्वयमितानि दिव्यवर्षाणि एवम् एतेषां सर्वेषां मानानां संयोजनेन ग्रन्थारम्भकालः आगतः विद्यते यस्य मानं पञ्च चत्वारि सप्त चत्वारि चत्वारि शून्यद्वयमितानि दिव्यवर्षाणि अर्थात् कल्पादितः इदानीं कल्पादितः सृष्टिरचनाकालानन्तरं सृष्ट्यादिकालानयनं तत्र कल्पादिसृष्ट्यादिकालयोः अन्तरं चत्वारि सप्त चत्वारि शून्यद्वयमितानि दिव्यवर्षाणि तत्र तावत् कल्पादिसन्धिः चत्वारि सप्त शून्यद्वयमितानि दिव्यवर्षाणि आद्यमनोः त्रीणि महायुगानि तत्र त्रीणि षट् शून्यत्रयमितानि दिव्यवर्षाणि चतुर्थमहायुगस्य कृतयुगं तत्र चत्वारि अष्ट शून्यद्वयमितानि दिव्यवर्षाणि त्रेतायुगस्य व्यतीतानि एकं षट् अष्ट शून्यद्वयमितानि दिव्यवर्षाणि एवं प्रकारेण यः आगतः कालः तस्य मानं चत्वारि सप्त चत्वारि शून्यद्वयमितानि दिव्यवर्षाणि अतः अनेन ज्ञायते यत् प्रथममनोः चतुर्थमहायुगस्य त्रेतायुगस्य एकाधिक अष्टशतोत्तर एकसहस्रतमे दिव्यवर्षे सृष्ट्यारम्भः जातः सृष्ट्यारम्भतः वर्तमानवैक्रमसंवत् यावत् पर्यन्तं यः कालः व्यतीतः तस्य आनयनम् इदानीं प्रदर्श्यते अर्थात् आद्यमनोः चतुर्थमहायुगस्य त्रेतायुगस्य गतवर्षाणि एक अष्ट शून्यद्वयमितानि दिव्यवर्षाणि आद्यमनोः चतुर्थमहायुगस्य द्वापरयुगस्य गतवर्षाणि द्वे चत्वारि शून्यद्वयमितानि दिव्यवर्षाणि आद्यमनोः चतुर्थमहायुगस्य कलियुगस्य गतवर्षाणि तत्र एकं द्वे शून्यद्वयमितानि दिव्यवर्षाणि
आद्यमनोः सप्तषष्टि महायुगानां गतवर्षाणि अष्टशून्यचत्वारि शून्यत्रयमितानि दिव्यवर्षाणि षण्मनूनां मन्वन्तरसन्धिनां गतवर्षाणि तत्र द्वे अष्ट अष्टशून्यद्वे दिव्यवर्षाणि षण्मनूनां गतवर्षाणि तत्र चत्वारि द्वे षड् शून्यचतुष्टयमितानि दिव्यवर्षाणि सप्तममनोः सप्तविंशति महायुगानां गतवर्षाणि तत्र त्रीणि द्वे चत्वारि शून्यत्रयमितानि दिव्यवर्षाणि अष्टाविंशतितमस्य महायुगीयकृतयुगस्य गतवर्षाणि तत्र चत्वारि अष्टशून्यद्वयमितानि दिव्यवर्षाणि अष्टाविंशतितमस्य महायुगीयद्वापरयुगस्य गतवर्षाणि द्वे चत्वारि शून्यद्वयमितानि दिव्यवर्षाणि अष्टाविंशतितमस्य महायुगीयत्रेतायुगस्य गतवर्षाणि तत्र त्रीणि षड् शून्यद्वयमितानि दिव्यवर्षाणि एवञ्च अष्टाविंशतितमस्य महायुगीयकलियुगस्य गतवर्षाणि तत्र चतुर्दश दिव्यवर्षाणि एवं प्रकारेण षष्ट्यादितः गतदिव्यवर्षाणि तेषां मानानि पञ्चचत्वारि त्रीणि त्रीणि शून्य एकचत्वारि दिव्यवर्षाणि भवन्ति एवञ्च सारांशरूपेण अस्याः सारण्याः एवं प्रकारेण वर्तते यत् कल्पादितः वैक्रम संवत वर्तमान वैक्रम संवत यावत् अर्थात एकसप्तत्यधिकद्विसहस्रतमे वैक्रम संवत पर्यन्तं यः मानः व्यतीतः तत्र दिव्यवर्षाणि पञ्च चत्वारि अष्ट शून्य चत्वारि एकं चत्वारि सौरवर्षप्रमाणेन एकं नव सप्त द्वे नव चत्वारि नव एकं एकं षड् कल्पादि षष्ट्यादिकालयोः मध्ये व्यतीतानि वर्षाणि तत्र दिव्यवर्षाणि चत्वारि सप्त चत्वारि शून्यद्वयं सौरवर्षप्रमाणेन एक सप्त शून्य षड् चत्वारि शून्यत्रयं षष्ट्यादितः वर्तमान वैक्रम संवत यावत् गतवर्षाणि यानि तानि दिव्यवर्षप्रमाणेन पञ्च चत्वारि त्रीणि त्रीणि शून्य एकं चत्वारि सौरवर्षप्रमाणेन च एकं नव पञ्च पञ्च अष्ट अष्ट पञ्च एकं एकं षट् एवं प्रकारेण अस्य पाठस्य यः सारांशः विद्यते इदानीं मया तद् उपस्थाप्यते। अस्य पाठस्य सारांशः यत् आर्षग्रन्थसूर्यसिद्धान्तानुसारं कल्पादिसृष्ट्यादिकालयोः मध्ये अन्तरं विद्यते कल्पारम्भात् चत्वारि सप्त चत्वारि शून्यद्वयमितानि दिव्यवर्षपर्यन्तं ब्रह्मणा ग्रहनक्षत्रदेवदानवमानवादिसृष्टिपदार्थानां रचना कृता तदनन्तरं सृष्ट्यारम्भः जातः। अत्र मतान्तरम् एव मुख्यकारणं वर्तते। वस्तुतः ग्रहस्पष्टीकरणप्रक्रियायाम् अस्य प्रयोजनाभावः विद्यते। यज्ञयागादिविधानेषु क्रियमाणे सङ्कल्पे कालविधाने आर्षत्वात् ग्रन्थेस्मिन् वर्णितप्रक्रियायाः एव प्रयोगः कुर्वन्ति जनाः। कल्पादितः चत्वारि सप्त चत्वारि शून्यद्वये दिव्यवर्षानन्तरं षष्ट्यारम्भाधारेण कल्पारम्भीयकृताब्दतुल्यसन्धिः आद्यमनोः त्रीणि महायुगानि चतुर्थमहायुगस्य कृतयुगं त्रेतायुगस्य च अष्टादशशतदिव्यवर्षाणि सृष्टिरचनायां व्यतीतानि। अग्रिमे एकाधिक अष्टशतोत्तरैकसहस्रतमे दिव्यवर्षे षष्ट्यारम्भः जातः। एवं प्रकारेण एकस्मिन् दिव्यवर्षे षष्ट्युत्तरत्रिशतसौरवर्षाणि भवन्ति। कल्पादितः ग्रन्थारम्भकालपर्यन्तं पञ्चचत्वारि सप्त चत्वारि चत्वारि शून्यद्वयमितानि दिव्यवर्षाणि वा सौरवर्षप्रमाणेन एकं नव सप्त शून्य सप्त अष्ट चत्वारि शून्यत्रयं मितानि सौरवर्षाणि जातानि। कल्पादितः वैक्रमसंवत एकसप्तत्यधिकद्विसहस्रपर्यन्तं पञ्चचत्वारि अष्ट शून्य चत्वारि एकचत्वारि दिव्याब्दाः वा सौरवर्षप्रमाणेन एक नव सप्त द्वि नव द्वि नव चत्वारि नव एक एक षष्ट सौराब्दाः व्यतीताः। एवं प्रकारेण षष्ट्यादितः ग्रन्थारम्भकालपर्यन्तं पञ्चचत्वारि द्वे सप्त शून्यत्रयमितानि दिव्यवर्षाणि व्यतीतानि। षष्ट्यादितः एकसप्तत्यधिकद्विसहस्रतमे वैक्रम संवत् पर्यन्तं
पंच चत्वारि त्रीणि त्रीणि शून्य एक चत्वारि दिव्याब्दाः तथा च एक नव पंच पंच अष्ट अष्ट पंच एक एक षष्ट सौराब्दाः याताः। इदानीम् आधुनिकपक्षे यः संवादः यः विसंवादः तत्र दृश्यते, अर्थात् आधुनिकवैज्ञानिका अपि सृष्ट्यारम्भविषये प्रयत्नशीलाः, परञ्च अद्यापि तेषु विसंवादः दृश्यते। अस्य पाठस्य अयं प्रकारेण वयं ज्ञातुं शक्नुमः यत् प्राचीनभारतीयज्योतिषशास्त्रीया या परम्परा, तत्र प्राचीनाचार्यैः सृष्ट्यारम्भविषये यः खलु मतम् उपस्थापितं तस्य मतस्य विश्लेषणम् अस्माभिर् अत्र कृतम्। एवं प्रकारेण आधुनिकविद्वद्भिः अपि किं कथ्यते विषयेऽस्मिन् तदपि उक्तम् इत्येव उक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्।